Please like and subscribe to Nisha's Classics and press the bell icon. ॐ अथ श्रीहनुमत्कवचम् श्रीसनत्कुमार उवाच कार्तवीर्यस्य कवचं कथितं ते मुनीश्वर मोहविध्वंसनं जैत्रं मारुते कवचं शृणु यस्य सन्धारणात् सद्य सर्वे नश्यन्त्युपद्रवाः भूतप्रेतारिजं दुःखं नाशमेति न संशयः एकदाहं गतो द्रष्टुं रामं रमयतां वरम् आनन्दवनिका संस्थं ध्यायन्तं स्वात्मनः पदम् तत्र रामं रमानाथं पूजितं त्रिदशेश्वरैः नमस्कृत्य तदादिष्टमासनं स्थितवान् पुरः तत्र सर्वं मया वृत्तं रावणस्य वधान्तकं पृष्टं प्रोवाच राजेन्द्र श्रीराम स्वयमादरात् तत्कथान्ते भगवान् मारुते कवचं ददौ मह्यं तत्ते प्रवक्ष्यामि न प्रकाशं हि कुत्रचित् भविष्यदेतन्निर्दिष्टं बालभावेन नारद श्रीरामेणाञ्जनासूनोर्भुक्तिमुक्तिप्रदायकम् अथ कवचम् हनुमात्पूर्वतः पातु दक्षिणे पवनात्मजः पातु प्रतीच्यामक्षघ्न सौम्ये सागरतारकः ऊर्ध्वं पातु कपिश्रेष्ठ केसरी प्रियनन्दनः अधस्ताद्विष्णुभक्तस्तु पातु मध्ये च पावनीः लङ्काविदाहकः पातु सर्वापभ्यो निरन्तरम् सुग्रीवसचिवः पातु मस्तकं वायुनन्दनः भालं पातु महावीरो भ्रुवोर्मध्ये निरन्तरम् नेत्रे छायापहारी च पातु नः प्लवगेश्वरः कपोलौ कर्णमूले च पातु श्रीरामकिङ्करः नासाग्रमञ्जनासूनुः पातु वक्त्रं हरीश्वरः पातु कण्ठे तु दैत्यारि स्कन्धौ पातु सुरारिजित् भुजौ पातु महातेजाकरौ च चरणायुधः नखान्नखायुधः पातु कुक्षौ पातु कपीश्वरः वक्षो मुद्रापहारी च पातु पार्श्वे भुजायुधः लङ्कानिभर्जनः पातु पृष्ठदेशे निरन्तरम् नाभिं श्रीरामभक्तस्तु कटिं पात्वनिलात्मजः गुह्यं पातु महाप्राज्ञसक्थिनी अतिथिप्रियः उरु च जानुनी पातु लङ्काप्रासादभञ्जनः जङ्घे पातु कपिश्रेष्ठो गुल्फौ पातु महाबलः अचलोद्धारकः पातु पादौ भास्करसन्निभः अङ्गानि पातु सत्त्वाढ्य पातु पादाङ्गुलिः सदा मुखाङ्गानि महाशूरः पातु रोमानि चात्मवान् दिवारात्रो त्रिलोकेषु सदा गतिसुतोऽवतु स्थितं व्रजन्तमासीनं पिबन्तं जक्षतं कपिः लोकोत्तरगुणः श्रीमान् पातु त्र्यम्बकसम्भवः प्रमत्तं वा शयानं गहनेऽम्बुनि स्थलेऽन्तरिक्षे ह्यग्नौ वा पर्वते सागरे द्रुमे सङ्ग्रामे सङ्कटे घोरे विराड्रूपधरोऽवतु डाकिनी शाकिनी मारी कालरात्रिमरीचिकाः शयानं मां विभूपातु पिशाचोरगराक्षसी दिव्यदेहधरो धीमान् सर्वसत्त्वभयङ्करः साधकेन्द्रावनः शश्वत् पातु सर्वत एव मां
यद्रूपं भीषणं दृष्ट्वा पलायन्ते भयानकाः स सर्वरूपः सर्वज्ञ सृष्टिस्थितिकरोऽवतु स्वयं ब्रह्मा स्वयं विष्णु साक्षाद्देवो महेश्वरः सूर्यमण्डलगः श्रीरः पातु कालत्रयेऽपि माम् यस्य शब्दमुपाकर्ण्य दैत्यदानवराक्षसाः देवा मनुष्यास्तिर्यञ्च स्थावराजङ्गमास्तथा सभयाभयनिर्मुक्ता भवन्ति स्वकृतानुगाः यस्यानेककथा पुण्या श्रूयन्ते प्रतिकल्पके सोऽवतात्साधकश्रेष्ठं सदा रामपरायणः वैधात्रधात्रप्रभृति यत्किञ्चिद्दृश्यतेऽत्यलम् विद्धि व्याप्तं यथा कीशरूपेणानञ्जनेन तत् यो विभुः सोऽहमेषोऽहं स्वीयः स्वयमनुर्वहत् ऋग्यजुषामरूपश्च प्रणवस्त्रीव्रतध्वरः तस्मै स्वस्मै च सर्वस्मै नतोऽस्म्यात्मसमाधिना अनेकानन्तब्रह्माण्डधृते ब्रह्मस्वरूपिणे समीरणात्मने तस्मै नतोऽस्म्यात्मस्वरूपिणे नमो हनुमते तस्मै नमो मारुतसूनवे नमः श्रीरामभक्ताय श्यामाय महते नमः नमो वानरवीराय सुग्रीवसख्यकारिणे लङ्काविदहनाथाय महासागरतारिणे सीताशोकविनाशाय राममुद्राधराय च रावणान्तनिदानाय नमः सर्वोत्तरात्मने मेघनादमखध्वंसकारणाय नमो नमः अशोकवनविध्वंसकारिणे जयदायिने वायुपुत्राय वीराय आकाशोदरगामिने वनपालशिरश्चेत्रे लङ्काप्रासादभञ्जिने ज्वलत्काञ्चनवर्णाय दीर्घलाङ्गूलधारिणे सौमित्री जयदात्रे च रामदूताय ते नमः अक्षस्य वधकर्त्रे च ब्रह्मशस्त्रनिवारिणे लक्ष्मणाङ्गमहाशक्तिजातक्षतविनाशिने रक्षोघ्नाय रिपुघ्नाय भूतघ्नाय नमो नमः वृक्षवानरवीरोघप्रासादाय नमो नमः परसैन्यबलघ्नाय शस्त्रास्त्रघ्नाय ते नमः विषघ्नाय द्विषघ्नाय भयघ्नाय नमो नमः महारिपुभयघ्नाय भक्तत्राणैककारिणे परप्रेरितमन्त्राणां यन्त्राणां स्तम्भकारिणे पयपाषाणतरणकारणाय नमो नमः बालार्कमण्डलग्रासकारिणे दुःखहारिणे नखायुधाय भीमाय दन्तायुधधराय च विहङ्गमाय शर्वाय वज्रदेहाय ते नमः प्रतिग्रामस्थितायाथ भूतप्रेतवधार्थिने करस्थशैलशस्त्राय रामशस्त्राय ते नमः कौपीनवाससेतुभ्यं रामभक्तिरताय च दक्षिणाशाभास्कराय सतां चन्द्रोदयात्मने कृत्याक्षतव्यथाघ्नाय सर्वक्लेशहराय च स्वाम्याज्ञापार्थसङ्ग्रामसख्यसञ्जयकारिणे भक्तानां दिव्यवादेषु सङ्ग्रामे जयकारिणे किल्किलाबुबुकाराय घोरशब्दकराय च सर्वाग्निव्याधिसंस्तम्भकारिणे भयहारिणे सदावनफलाहार सन्तृप्ताय विशेषतः महार्णवशिलाबद्धसेतुबन्धाय ते नमः
इत्येतत् कथितं विप्रमारुते कवचं शिवम् यस्मे कस्मेन दातव्यं रक्षणीयं प्रयत्नतः अष्टगन्धैर्विलिख्याथ कवचं धारयेतु यः कण्ठे वा दक्षिणे बाहौ जयस्तस्य पदे पदे किं पुनर्बहुनोक्तेन साधितं लक्ष्यमादरात् प्रजप्तमेतत् कवचं साध्यं चापि साधयेत् इति श्रीबृहन्नारदीयपुराणे पूर्वभागे बृहदुपाख्याने तृतीयपादे हनुमत्कवचनिरूपणं नामाष्टसप्ततितमोऽध्यायः।